त्वया श्रेयप्रवरान्विता वसिष्ठगोत्रोद्भवस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य श्री सच्चिदानन्दस्वरूपस्य सूर्यवंशपावनस्य श्रीमदिक्ष्वाकुकुलवंशोद्भवस्य श्रीरघुमहाराजवर्मणः प्रपौत्राय अजमहाराजवर्मणः पौत्राय दशरथमहाराजवर्मणः पुत्राय चक्रवर्ति सार्वभौमाय श्रीमहाविष्णु अवतारभूताय भरतखण्ड आत्मस्वरूपाय श्रीपट्टाभिरामचन्द्रस्वामिने। श्रीरामचन्द्रं सीता लक्ष्मण भरत शत्रुघ्न सहित सदा।